श्री गुरुभ्यो नमः। हरि ओम। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्वरदवक्त्राद्याः पारिषद्याः परस्ततम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। Bhagwan's grace, let us continue today with Bhagwan's grace. Let us we'll go through reciting all the sutras, 200 and odd sutras in Sanskrit, so you can follow it on the copies that you have. Atha yoga anusasanam. Yogaha chitta vritti nirodhaha. Tada drashtuhu swarupe avasthanam. Vritti सारूप्यम इतरत्र. वृत्तयः पंचतय्यः कृष्टा अक्लिष्टाः. प्रमाण विपर्यय विकल्प निद्रा मृतयः. प्रत्यक्ष अनुमान आगमाः प्रमाणानि. विपर्यय मिथ्या ज्ञानं तत् रूप प्रतिष्ठम्. शब्द ज्ञान अनुपाति वस्तु शून्यो विकल्पः. अभाव प्रत्यय आलंबना वृत्तिः निद्रा. अनुभूत विषया संप्रमोषः स्मृतिः. अभ्यास वैराग्याभ्यानां तन्निरोधः. तत्र स्थितौ यत्न अभ्यासः. स तु दीर्घकाल नैरन्तर्य तत्कारा सेवितः दृढ़ भूमिः. दृष्ट अनुस्रविक विषय वितृष्णस्य वशीकार संज्ञा वैराग्यम्. तत्परं पुरुष ख्यातेः गुण वैतृष्ण्यम्. वितर्क विचार आनंद अस्मित अनुगमात् संप्रज्ञातः. विराम प्रत्यय अभ्यास पूर्वः संस्कार देशोः अन्यः. भव प्रत्यय विदेह प्रकृति लयानाम्. श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतः येषाम्. तीव्र संवेगानाम् आसन्नः. मृद मध्य आदि मात्रत्वात् ततोपि विशेषः. ईश्वर प्रणिधानात्वा. क्लेश कर्म विपाक क्षयैः अपरामृष्टः पुरुष विशेष ईश्वरः. तत्र निरतिशय सर्वज्ञत्व बीजम्. पूर्वेषाम् अपि गुरुः कालेन अनवच्छेदात्. तस्य वाचकः प्रणवः. तत् जपः तत् अर्थभावनम्. ततः प्रत्यक चेतन अधिगमो अपि अंतराया भावः च. व्याधि ध्यान संशय प्रसाद लस्य विरति भ्रांति दर्शन आलब्ध भूमिकत्व अनवस्थितत्वानि चित्त विक्षेप अस्तेः अंतरायाः. दुःख धौर मनस्य अंगमे जयत्व. श्वास प्रश्वास विक्षेप सह भुवः. तत्प्रतिषेधार्थम् एकत्व अभ्यासः. मैत्री करुणा मुदितो उपेक्षानां
सुख दुःख पुण्य अपुण्य विषयाणां भावनातः चित्त प्रसादनम् प्रच्छद्दन विधारणाभ्यां वा प्राणाख्यः विषयवती वा प्रवृत्तिः उत्पन्ना मनसः स्थिति निबन्धिनी विशोका वा ज्योतिष्मती वीतराग विषयं वा चित्तम् स्वप्न निद्रा ज्ञानालंबनं वा यथा अभिमत ध्यानात्वा परमाणु परममहोत्वान्तोस्य वशीकारः क्षीणवृत्तेः अभिजातस्येव मनेः ग्रहीतृः ग्रहण ग्राह्येषु तत् जनता समापत्तिः तत्र श्रद्धार्थ ज्ञान विकल्पैः संकीर्णा सवितर्का समापत्तिः स्मृति परिशुद्धौ स्वरूप शून्येवार्थ मात्र निर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्म विषया व्याख्याता सूक्ष्म विषयत्वत् अज्जालिंग पर्यवसानम् तायेव सबीजः समाधिः निर्विचार वैसारध्ये अध्यात्म प्रसादः ऋतुंबरा तत्र प्रज्ञा श्रुत अनुमान प्रज्ञा अभ्यामन्य विषया विशेषार्थत्वात् तज्जः संस्कारः अन्य संस्कार प्रतिबंधी तस्यापि विरोधे सर्व निरोधात् निर्बीजः समाधिः। सेक्शन 2 तपः स्वाध्याय ईश्वर प्रणिधानानि क्रिया योगः समाधि भावनार्थः क्लेश तनुकरणार्थश्च अविद्य अस्मिता राग द्वेष अभिनिवेशाः क्लेशाः अविद्या क्षेत्रम् उत्तरेषां प्रसुप्त तनु विच्छिन्न उदाराणाम् अनित्या असुचित दुख अनात्मसु नित्य सुचि सुखात्मख्यातिः अविद्या दृग दर्शन सत्योः एकात्मतैव अस्मिता सुख अनुसयी रागः दुख अनुसयी द्वेषः स्वर सवाही विदुषोऽपि तथा आरूढ़ः अभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानयेयाः तत् अवृत्तयः क्लेशामूलः कर्माशयो दृष्टा अदृष्ट जन्म वेदनीयः सति मूले तद् विपाकः जाति आयुः भोगाः ते ह्लाड परिताप फलाः पुण्य अपुण्य हेतुत्वात् परिणामताप संस्कार दुःखैः गुणवृत्ति विरोधाः च दुःखमेव सर्वं विवेकिनः हेयं दुःखम् अनागतम् दृष्ट दृश्ययोः संयोगः हेय हेतुः प्रकाश क्रिया स्थिति शीलं भूतेन्द्रियात्मकं भोग अपवर्गार्थं दृश्यम् विशेष अविशेष लिंगमात्र अलिंगानि गुणपर्वाणि दृष्टा दृष्टिमात्रः
शुद्धः अपि प्रत्यय अनुपस्यः तत् अर्थ एव दृश्यः दृश्यस्य आत्मा तत् अर्थ एव दृश्यस्य आत्मा कृतार्थं प्रति नष्टमपि अनष्ट तत् अन्य साधारणत्वात् स्वामी सत्योः स्वरूप उपलब्धि हेतुः संयोगः तस्य हेतुः अविद्या तत् अभावात् संयोग अभावः आनं तत् दृशेः कैवल्यम् विवेक ख्यातिः अविप्लवा हान उपायः तस्य शब्दधा प्रान्तभूमिः प्रज्ञा योगा अंगानु अनुष्ठानात् शुद्धि क्षये ज्ञान दीप्तिराह विवेक ख्यातेः यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयोः अष्टौ अंगानि अहिंसा सत्यातेय ब्रह्मचर्य अपरिग्रह यमाः एते जाति देश काल समयानवच्छिन्नाः सार्वभौम महाव्रतम् शौच संतोष तपः स्वाध्याय ईश्वर प्रणिधानानि नियमाः वितर्क बाधने प्रतिपक्ष भावनम् वितर्क किं साधयः कृतकारित अनुमोदित लोभ क्रोध मोह पूर्वक मुदु मध्य आदि मात्रा दुःख ज्ञान अनंत फल इति प्रतिपक्ष भावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्य प्रतिष्ठायां क्रियाफल आश्रयत्वम् अस्तेय प्रतिष्ठायां सर्वरन्तोरपस्थानम् सर्व अंतोः उपस्थानम् ब्रह्मचर्य प्रतिष्ठायां वीर्य लाभः अपरिग्रह स्थैर्ये जन्मकत अंता संबोधः शौचात्वा अंग जुगुप्सां परेः असंसर्गः सत्तशुद्धि सौ मनस्य एकाग्रय इंद्रिय जयात्म दर्शन योग्यत्वानि च संतोषात् अनुत्तमः सुख लाभः काय इंद्रिय सिद्धि शुद्धि क्षय चयात् तपसः स्वाध्याय दिष्टे स्वाध्यायात् इष्ट देवता संप्रयोगः स्वाध्यायात् इष्ट देवता संप्रयोगः समाधि सिद्धि ईश्वर प्रणिधानात् स्थिः सुखम आसनम प्रयत्न शैथिल्य अनंत समापत्तिभ्यां ततो द्वंद्वा अनभिघातः तस्मिन् सति श्वास प्रश्वासयोः गति विच्छेदः प्राणायामः ब्राह्म्याभ्यन्तरः संवृत्तिः देशकाल संख्याभिः परिदृष्टः दीर्घ सूक्ष्मः बाह्याभि अंतर विषया शेपी चतुर्थः ततः क्षीयते प्रकाश आवरणम् धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्वरूप अनुकार इव इंद्रियाणां प्रत्याहारः ततः परमावस्यते इंद्रियाणाम् सेक्शन नंबर 3 देशबन्धः चित्तस्य धारणा तत्र प्रत्यय एकतानता ध्यानम् तत् एवार्थमात्र निर्भासं स्वरूप शून्यम् इव समाधिः स्वयं एकत्र संयमः
तत् जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयम् अन्तरङ्गं पूर्वेभ्यः तत् अपि बहिरङ्गं निर्बीजस्य व्युत्थान निरोध संस्कारयोः अभिभव प्रादुर्भावः निरोध क्षण चित्तान्वयोः निरोध परिणामः तस्य प्रशांत वाहिता संस्कारात् सर्वार्थ एकाग्रतयोः क्षयोदयौ चित्तस्य समाधि परिणामः शान्तोदितौ तुल्य प्रत्यय चित्तस्य एकाग्रता परिणामः एतेन भूतेन्द्रियेषु धर्म लक्षण अवस्था परिणामा व्याख्यातः शांतो उदिता व्यपदेस्य धर्माणि उपासौ धर्मी क्रमायन्यत्वं परिणाम अन्यत्वे हेतुः परिणामत्रय संयमात् अतीत अनागत ज्ञानम् शब्दार्थ प्रत्यय अनामितः एतर अध्यासात् संकरः तत् प्रतिभाग संयमात् सर्वभूत उत ज्ञानम् संस्कार साक्षात् करणात् पूर्वजाति ज्ञानम् प्रत्ययस्य परचित्त ज्ञानम् न च तत् सालम्बनम् तस्य अविषयी भूतत्वात् कायरूप संयम्यात् तत् अग्राह्य शक्तिः स्तम्भे चक्षुः प्रकाश असंयोगेः अंतर्धानम् एतेन शब्दादि अंतर्धानम् उक्तम् सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् अपरान्त ज्ञानम् अरिष्ठेभ्यः वा मैत्र्यादिषु बलानि बलेषु हस्ति बलादीनि प्रवृत्य आलोक्य अन्यासात् सूक्ष्म व्यवहित विप्रकृष्ट ज्ञानम् भुवन ज्ञानम् सूर्ये संयमात् चन्द्रे ताराव्यूह ज्ञानम् ध्रुवे तद्गति ज्ञानम् नाभिचक्रे कायव्यूह ज्ञानम् कण्ठकूपे क्षुत्पिपासा अनुवृत्तिः कूर्मनाढ्यां स्थैर्यम् मूर्धज्योतिषु सिद्धदर्शनम् प्रातिबाध्वा सर्वम् हृदये चित्तसंवित् सत्त्वपुरुषयोः अत्यन्त असंकीर्णयोः प्रत्यय अविशेषात् भोगः परार्थत्वात् पार्थसंयमात् पुरुषज्ञानम् ततः प्रतिभ श्रावण वेदना दर्शा स्वाद वार्ता जायन्ते ततः प्रतिभ श्रावण वेदना दर्शा स्वाद वार्ता जायन्ते ते समाधौ उपसर्गा विस्थाने विद्धयः बन्धकारण शैथिल्यात् प्रचार संवेदनाः च चित्तस्य परशरीरावेशः उदान जयात् जलप कंटक आदिश्व संग उत्क्रांतिः च समान जयात् प्रज्वलनम् श्रोत्र आकाशयोः संबंध संयमात् दिव्यं श्रोत्रम् काय आकाशयोः संबंध संयमात् लघु स्थूल समापत्तेः आकाश गमनम् बहिः अकल्पिता वृत्तिः महाविदेहा ततः प्रकाश आवरण क्षयः स्थूल स्वरूप सूक्ष्म अन्वयार्थवत् संयमात् भूत जयः ततो अनिमादि प्रादुर्भावः काय संपन्तत् धर्माणि अभिघातश्च रूप लावण्य बल
वज्र सहननत्वानि काय संपत् ग्रहण स्वरूप अस्मित अन्वयार्थवत् संयमात् इंद्रिय जयः अतः मनोजवित्वं विकरण भावः प्रधान जयः च तत् पुरुषान्यत्य तत्व पुरुष अन्यथा ख्याति मात्रस्य सर्वभाव अधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्येत् अपि दोष बीज क्षये कैवल्यम् तानि उपनिमन्त्रणे संकरस्मयाकरणं पुनरिष्ठ प्रसंगात् क्षण तत्क्रमयोः संयमात् विवेकजं ज्ञानम् जाति लक्षण देशैः अन्यताः अनवच्छेदात् तुल्य योगः ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वत्ता विषयम् अक्रमं चेति विवेकजं ज्ञानम् सत्त्वपुरुषयोः शुद्धि साम्ये कैवल्यम् इति सेक्शन 4 जन्म औषधि मंत्र तपः समाधिजाः सिद्धयः जाति अंतर परिणामः प्रकृत्या प्रकृति अपूरात् निमित्त निमित्तम प्रयोजकम् प्रकृतीनां वर्ण भेदः तु ततः क्षेत्रिकत्वत् निर्माण चित्त अन्य अस्मित मात्रात् प्रवृत्ति भेदे प्रयोजकम् चित्तम् एकम् अनेकेषां तत्र ध्यान ध्यान ध्यानज मनाशयम् तत्र ध्यानज मन आशयम् कर्मा कर्माः शुक्ला कृष्णं योगिनः त्रिविधम् इतः येषाम् ततः तत् विपाक अनुगुणानाम् एव अभिव्यक्तिः वासनानां जाति देश काल व्यवहितानाम् अपि अनन्तत्वं स्मृति संस्कारयोः एकरूपत्वात् तासाम् अनादित्वं च आशिषः नित्यत्वात् हेतुः फल आश्रया आलम्बने संगृहीतत्वात् येषाम् अभावे तत् अभावः अतीत अनागतं स्वरूपतोः हि यद्व भेदाः धर्माणां ते व्यक्त सूक्ष्म गुणात्मानः परिणाम एकत्वात् वस्तु तत्वम् वस्तु साम्ये चित्त भेदात् तयोः विभक्तः पंथाः न च एक चित्त तंत्रं वस्तु तत् अप्रमाणकं तदा किं स्यात् तत् उपराग उपेक्षितत्वात् चित्तस्य वस्तु ज्ञातात् ज्ञातम् तदा ज्ञाताः चित्तवृत्तय तत् प्रभोः पुरुषस्य अपरिणामित्वात् न तत् स्वाभासं दृश्यत्वात् एकसमये च उभय अनवधारणम् चित्त अंतर दृश्ये बुद्धि बुद्धेः रति प्रसंगः स्मृति संस्कारः च चित्तेः अप्रति संक्रमयात् तदा अकार अर्थौ स्वबुद्धि संवेदनम् दृष्ट दृश्य उपरक्तं चित्तं सर्वार्थम् तत् असंख्ययेवा असंख्येय वासनाभिः चित्रम् अपि परार्थं संहृत्य कारित्वात् विशेष दर्शन आत्मभाव भावना निवृत्तिः तदा विवेक निम्नं कैवल्य प्रागभाव चित्तम् तच्चित्रेषु प्रत्यय अंतराणि संस्कारेभ्यः हानम् येषां क्लेशवत् उक्तम् प्रसंख्याने अपि अकूसिदस्य सर्वस्था
विवेकख्यातेः धर्मवेगः समाधिः ततः क्लेशकर्मनिवृत्तिः सदा सर्व आवरणम् अलापेः तस्य ज्ञानस्य अनन्त्यात् ज्ञेयम् अल्पम् ततः कृतार्थानां परिणाम समाप्तिः गुणानां क्षण प्रतियोगी परिणाम अपरांत निर्ग्राह्याः क्रमः पुरुषार्थ शून्यानां गुणानां प्रति प्रथवः कैवल्यं स्वरूप प्रतिष्ठा वा चित्तिशक्तेः इति। ओम श्री गुरुभ्यो नमः। हरिः ओम। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। ओम शांति शांति शांति। हरिः ओम।